सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा ॐ शान्ति शान्ति शान्तिः। अम्भस्य पारे भुवनस्य मध्ये नाकस्य पृष्ठे महतो महीयान् शुक्रेण ज्योतिगुंसि समनुप्रविष्टः प्रजापतिश्चरति गर्भे अन्तः यस्मिन्निदगुं सञ्च विचैति सर्वं यस्मिन् देवा अधिविश्वे निषेदुः तदेव भूतं तदुभौ यमा इदं तदक्षरे परमे व्योमन् येनावृतं कञ्च दिवं महीं च येनादित्यस्तपति तेजसा भ्राजसा च यमन्तः समुद्रे कवयो वयन्ति यदक्षरे परमे प्रजाः यतः प्रसूता जगतः प्रसूतितो येन जीवान् व्यचसति पुरुषान् पशूंश्च विवेश भूतानि चराचराणि अतः परं नान्यदनीयसगुं हि परात्परं यन्महतो महान्तम् यदेकमं व्यक्तमनन्तरूपं विश्वं पुराणं तमसः परस्तात् तदेवर्तं तदु सत्यमाहुस्तदेव ब्रह्म परमं कवीनाम् इष्टापुश्च सर्वशः अर्धमासा मासा ऋतवः संवत्सरश्च कल्पन्ताम् स आपः पृथुघे उभे इमे अन्तरिक्षमथो सुवः नैनमूर्ध्वन्न तिर्यञ्चन्न मध्ये परिजग्रभत् न तस्येषे कश्चन तस्य नाम महद्यशः न सन्दृशे तिष्ठति नः पत्यं मुखास्तिष्ठति विश्वतो मुखः विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्तमुत विश्वतस्मात् सम्बाहुभ्यान्नमति सम्पतत्रैर्द्यावः पृथिवी जनयन् देव एकः वेनस्तत्पश्यन् विश्वभुवनानि विद्वान् यत्र विश्वं भवत्येकनीलम् यस्मिन्निदकं सञ्च विचैककुं स ओतः प्रोतश्च विभुः प्रजासु प्रदद्भोजे अमृतन्नु विद्वान् गन्धर्वो नाम निहितं गुहासु इभ्यस्वजातवेदोपघ्नन्निरृतिं मम पशुगुश्च मह्यमावह जीवनं च दिशो दिशा मानुमात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दिः प्रचोदयात् तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात् वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्मः प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्वज्रनखाय विद्महे तीक्ष्णतर्कृष्णाय धीमहि तन्नो नारसिंहः प्रचोदयात्
कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् वैश्वानराय विद्महे लालीलाय धीमहि तन्नो अग्निः प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात् सहस्रपरमा देवी अन्ते विष्णुक्रान्ते वसुन्धरा शिरसा धारयिष्यामि रक्षस्व मां पदे पदे भूमिर्धेनुर्धरणी लोकधारिणी उद्धृता शिवराहेण कृष्णेन शतबाहुना मृत्तिके हन मे पापं यन्मया दुष्कृतं कृतम् मृत्तिके ब्रह्मदत्तासि काश्यपेनाभिमन्त्रिता मृत्तिके देहि मे पुष्टिं त्वयि सर्वं प्रतिष्ठितम् मृत्तिके प्रतिष्ठिते सर्वं तन्मे निर्नुद मृत्तिथाः गन्धद्वारान्दुराधर्षान् नित्यपुष्टाङ्करेषिणीम् ईश्वरीकं सर्वभूतानां तामिहोपह्वये श्रियम् श्रीर्मे भजतु अलक्ष्मीर्मे नश्यतु विष्णुमुखा वै देवाश्छन्दोभिरिमाल्लोकाननपजय्यमभ्यजयन् महागुं इन्द्रो वज्रबाहुः षोडशी शर्म यच्छतु स्वस्ति नो मघवा करोतु हन्तु पाप्मानं योऽस्मान् द्वेष्टि सोमानग्स्वरणं कृणुहि ब्रह्मणस्पते कक्षीवन्तं य औषिजम् शरीरं यज्ञशमलं कुशीतं तस्मिन् सीदतु योऽस्मान् द्वेष्टि चरणं पवित्रं विदतं पुराणं येन पूतस्तरति दुष्कृतानि तेन पवित्रेण शुद्धेन पूता अतिपाप्मानमरातिं तरेम सजोषा इन्द्रसगनो मरुद्भिः सोमं पिबवृत्रहञ्छूरविद्वान् जहि शत्रुकं रपमृधो नु तस्माथा भयं कृणुहि विश्वतो नः सुमित्रा न आपपोषधयः सन्तु दुर्मित्रास्तस्मै भूयासुर्योऽस्मान् द्वेष्टियं च भयं विष्मः आपोहिष्ठामयो भुवस्तान ऊर्जेन धातन महेरणाय चक्षसे यो वः शिवतमोरसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामभो यस्य क्षयाय जिन्वथ आपो जनयथा च नः हिरण्यशृङ्गं वरुणं प्रपद्ये तीर्थं मे देहि याचितः यन्मया भुक्तमसाधूनां पापे समुद्राकर्णवादधि संवत्सरी अहोरात्राणि विदधद्विश्वस्य मिषतो वशी सूर्याचन्द्रमसौ धाता यथा पूर्वमकल्पयत् दिवं च पृथिवीं चान्तरिक्षमथो सुवः यत्पृथिव्यागुं रजस्वमान्तरिक्षे विरोदसी इवागस्तदापो वरुणः पुनाद्वघमर्षणः पुनन्तु वसवः पुनातु वरुणः पुनाद्वघमर्षणः एष भूतस्य मध्ये भुवनस्य गोप्ता जय जय राम कृष्ण हरि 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 जय जय
पाहि